अस्याम ईपीजी संस्कृत पाठशालायां भवतां समेषां स्वागतम। मम नाम डॉक्टर सुंदर नारायण झा, श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य वेद विभागे सहायकाचार्य पदे कार्यरतोऽस्मि। अद्यतनीये पाठे वयं ऋग्वैदिक सूक्तानां पाठः नासदीय सूक्तमधिकृत्य पाठः प्रचलिष्यति। तत्र नासदीय सूक्तोक्त मंत्राणां व्याख्यानपुरस्सरं पाठः विधीयते। आदौ प्रस्तावना। भवन्तः सर्वे जानन्ति यद् विद्-ज्ञाने धातोः वेद शब्दस्य निष्पत्तिः भवति। विद् धातोः चुरादि प्रकरणे भगवता पाणिनिना सिद्धांत कौमुद्यां चतुर्थसु अर्थेषु प्रयोगो विहितः। तत्र विद्-ज्ञाने, विद्-लृ-लाभे, विद्-सत्तायां, विद्-विचारणे इति चत्वारो धातवः। तेषां धात्वर्थानां क्रमेण वेदानां चत्वारो अर्थाः भवन्ति। विद्-ज्ञाने इति धातोः ज्ञानम् इति अर्थः। विद्-लृ-लाभे इति धातोः वेद शब्दस्य अर्थो भवति लाभः। विद्-विचारणे इति धातोः वेद शब्दस्य अर्थो भवति विचारः। विद्-सत्तायाम् इति धातोः वेद शब्दस्यार्थो भवति सत्ता। तेन ज्ञानं, लाभः, विचारः, सत्ता च इति चत्वारो अर्थाः वेद शब्दस्य भवन्ति। एतदेव अभिलक्षीकृत्य विदन्ते लभन्ते धर्मादि पुरुषार्थाः यैः ते वेदाः इति उक्तं सायणाचार्येण। धर्मादि पुरुषार्थाः इति कथनेन चत्वारो पुरुषार्थाः भवन्ति इत्यस्यापि बोधो भवति। ते चत्वारः पुरुषार्थाः धर्म, अर्थ, काम, मोक्ष इति चत्वारः सन्ति। ज्ञान साधनेन धर्मस्य प्राप्तिः भवति। अतएव विद्-ज्ञाने धातोः धर्मस्य संबन्धः। विद्-लृ-लाभे धर्मणा किं लभ्यते इत्यस्य विषये इत्यस्मिन् विषये उच्यते यत् धर्मणा अर्थः लभ्यते। अर्थस्य लाभः भवति। धर्मणा भवति अर्थस्य लाभः। धनात् धर्मं ततः सुखम्। अर्थेन सह धर्मस्य संयोगो विद्यते। समभाव संयोगः वर्तते। अर्थेन विना धर्मं नाचरितुं शक्यते। अर्थं विना यज्ञानुष्ठानं न भवितुमर्हति। अतएव अर्थस्य आवश्यकता भवति धर्माचरणाय। तेन धर्मणा अर्थस्य यः लाभः भवति सः अर्थः यज्ञानुष्ठानाय प्रयुज्यते। अधर्मेण प्राप्तं धनम् अधर्मसु कृत्येषु प्रयुक्तं भवति। तिस्रो गतयो भवन्ति वित्तस्य इति नीतिविदो वदन्ति। दानं भोगो नाशः इति। धनस्य दानं प्रशस्तम्। यदि दानं न क्रियते भोगः करणीयः। भोगोऽपि न क्रियते चेत् तर्हि तस्य धनस्य नाशः तु भवत्येव। अतएव दानं भोगो नाशः तिस्रो गतयो भवन्ति वित्तस्य। यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति। यह दानं न करोति धनस्य, यह भोगोऽपि न करोति तस्य धनस्य तु नाशः निश्चितमेव।
अतएव धन प्राप्ति धन लाभ भवेत्। अतएव विज्ञाने धातो धर्मस्य प्राप्ति विद्लरि लाभे धातो धन लाभ इति उक्तम्। इदानीं पुनः धन लाभानन्तरं विचारः क्रियते, अस्य धनस्य प्रयोगः कथं करणीयः, सत्कर्मसु प्रयोगः करणीयः असत्कर्मसु प्रयोगः करणीयो वा। तत्र इदम् उच्यते यत् यदि धनस्य प्रयोगः सत्कर्मसु क्रियते, यज्ञानुष्ठानादिषु क्रियते, तर्हि तत्फलं स्वर्गाय भवति, यशसे भवति। यज्ञो वै श्रेष्ठतमं कर्म, सर्वेषु कर्मसु श्रेष्ठतमं कर्मं यज्ञानुष्ठानम्। यज्ञानुष्ठानाय लब्धस्य धनस्य प्रयोगः क्रियते चेत् तस्य धनस्य सदुपयोगः, अन्यत्र क्रियते चेत् असत्प्रयोगः। असत्प्रयोगे कृते सति तस्य प्राप्तस्य धनस्य सम्यक् प्रयोगो न विहितः इत्येव बुध्यते। अतः विचारणा क्रियते। तस्मात् तृतीयोऽयम् अर्थः विद्विचारणे धातो विचारः भवति। तेन कामना क्रियते यत् कथं कियत् धनम् अस्माभिः प्राप्तव्यम्, प्राप्तस्य धनस्य किं करणीयम् इत्यादिकाः कामनाः क्रियन्ते। तस्मात् पुरुषार्थ चतुष्टयेषु यः तृतीयः कामः सः वेदस्य चतुर्षु अर्थेषु विचारणा इत्यनेन सह संबन्धितो वर्तते। यदा ज्ञानं लब्धं, लाभः प्राप्तः, विचारः कृतः, विचार्य सम्यक् कार्यं प्रतिपाद्यते चेत् सत्तामाप्नोति। कीदृशीं सत्तामाप्नोति? ब्रह्म सत्तामाप्नोति। तज्ज्ञात्वा तद्वान् भवति। ब्रह्मविद् ब्रह्मैव भवति। तद्ब्रह्म ज्ञात्वा ब्रह्मैव भवति, तत्सदृशं भवति। सत्तां प्राप्नोति, ब्रह्म सत्तामाप्नोति। ब्रह्म सत्ता प्राप्तिः एव मोक्षस्य बोधकः। तेन पुरुषार्थ चतुष्टयेषु यः चतुर्थः पुरुषार्थः मोक्षरूपेण प्रोक्तः, तस्य संबंधः वेदस्य चतुर्थेन अर्थेन सत्ता विद्सत्तायाम् इति धातोः सत्तया सह घटते। अतः वेदस्य यः चत्वारो अर्थाः ते पुरुषार्थ चतुष्टयस्य साधने सहयोगात्मकाः सन्ति। तस्मात् विद्यन्ते धर्मादयः पुरुषार्थाः यैः ते वेदाः इति कथनं युक्तियुक्तमेव वर्तते। मोक्षः इति कथनेन मोक्षकृते यद् ज्ञानम् अस्माभिः प्रयुज्यते तद् ज्ञानं किम्, तद् व्यतिरिक्तं ज्ञानं किम् इत्यस्मिन् विषये भगवता अमरसिंहेन उक्तम्। मोक्षे धीर्ज्ञान मन्यत्र विज्ञानं शिल्पशास्त्रयोः। मोक्षे या धी प्रयुज्यते सा धीः ज्ञानम् इत्युच्यते। शिल्पशास्त्रयोः यस्य ज्ञानस्य प्रयोगः क्रियते तद् ज्ञानं विज्ञानम् इत्युच्यते। विशिष्टं यद् ज्ञानं तद् विज्ञानम्। इदानीं मोक्षः प्राप्तये यद् वेदस्य प्रयोगः, विज्ञाने धातोः ज्ञानस्य प्रयोगः सविहितः। तेन ज्ञान माध्यमेन विज्ञानस्य प्राप्तिः भवति। विज्ञानं तनुते यज्ञः, तस्य विज्ञानस्य विस्तारः यज्ञेन भवति। अतएव यज्ञानुष्ठानं विज्ञान प्राप्ति साधनम् अस्ति
नास्त्यत्र काचित् विप्रतिपत्तिः। तर्हि वेदाः पौरुषेयाः उत वा पौरुषेयाः इति प्रश्नः समागच्छति। सो परमात्मा पुरुषः यथा सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं सर्वतो वृत्वा त्यतिष्ठद्दशाङ्गुलम्। अत्र स परमात्मा पुरुषः उक्तः। तस्य पुरुषस्य श्वासोच्छ्वासयोः वेद मंत्रस्य प्रवृत्तिर्दृश्यते। अतएव सायणाचार्येण स्वकीय भाष्यस्य आदौ मंगलाचरणं कृतं। यस्य निःश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममेतमहं वन्दे विद्यातीर्थमहेश्वरम्। यस्य परमात्मनः निःश्वसितं वेदाः सन्ति। इमे वेदाः यस्य परमात्मनः निःश्वासभूताः सन्ति। श्वासोच्छ्वासे येषां वेदाः तिष्ठन्ति स परमात्मा पुरुषः अस्ति। तस्य श्वासोच्छ्वास रूपोऽयं वेदः पुरुषात् कृतप्रयत्नः पौरुषेयः इति केचन वदन्ति। नास्त्यत्र काचित् विप्रतिपत्तिः। तथापि पौरुषेयः इति कथनेन लौकिक जनेभ्यः कृतः कालिदासेभ्यः यः ग्रन्थः लिखितः स पौरुषेयः। अस्माभिः ये ग्रन्थाः लिख्यन्ते ते ग्रन्थाः पौरुषेयाः। परन्तु वेदाः परम पुरुषात् प्राप्ताः सन्ति। तस्मात् ते पौरुषेयाः न अपौरुषेयाः यतो हि अलौकिकाः। अस्य स्पष्टीकरणं सायणाचार्येण ऋग्वेद भाष्य भूमिकायां तत्रैव कृतम्। इष्टप्राप्त्यनिष्ट परिहारयोरलौकिकमुपायं यो ग्रन्थो वेदयति स वेदः। वेदः इत्यस्य परिभाषा प्रदत्ता। किम् इष्टप्राप्तिः? इष्टं नाम किं? यत् अस्माकं कृते लाभप्रदं कल्याणकरं अभीप्सितं तत् इष्टम्। यत् अस्माकं अभिलाषापूर्तये समागतं तत् इष्टम्। इष्टस्य प्राप्तिः। अनिष्टं नाम किं? यत् अस्माभिः न काम्यते तत् अनिष्टम्। अस्माभिः किं काम्यते? विश्वकल्याणम्। विश्वकल्याणम् इष्टम्। विश्वकल्याण भावनया इष्टं यज्ञं भावयेत् इति प्रयोगः। विश्वस्य कल्याणं यज्ञानुष्ठानेन भवति इति सत्यं। तेन इष्टस्य प्राप्तिः। इष्टस्य प्राप्तिः इत्युक्ते अस्माकं सर्वेषां कल्याणावाप्तिः। अनिष्टस्य परिहारः। अनिष्टस्य अनिच्छितस्य फलस्य। अनिच्छितं फलम् इत्युक्ते अस्माकं कल्याणं यत्र निहितं नास्ति तादृशं यत् फलं वयं प्राप्नुमः तत् फलम् अनिष्टम्। यथा अकाल वृष्टिः अनिष्टं खलु। तद् यदा भवति सस्यानि नश्यन्ति, अन्ये उपद्रवाः भवन्ति। यदि समयानुसारं वृष्टिः न भवति तर्हि अत्र सस्यानि नष्टानि भवन्ति। जीवानां जीवनं कठिनं भवति। अतएव इष्टस्य प्राप्तिः अनिष्टस्य परिहारः। अनिष्टः परिहार इति कथनेन तादृशानाम् अनिष्टजनकानां फलानां परिहारः भवेत् इति बुध्यते। उभयोः कृते इष्टस्य प्राप्तिः अनिष्टस्य च परिहारः इष्टप्राप्त्यनिष्ट परिहारयोः उभयोः कृते अलौकिकम् उपायं यो ग्रन्थो वेदयति। लौकिकः उपायः तु सर्वे जना जानन्त्येव कुर्वन्त्यपि, परन्तु कदाचित् एवं दृश्यते यत् लौकिकेन उपायेन इदं कार्यं न सिद्ध्यति। तर्हि अस्माभिः भगवतः शरणे गम्यते, परमात्मनः पूजा क्रियते, यज्ञानुष्ठानादिकं
क्रियते तेन देवाः प्रसन्नाः भवन्ति अभीप्सितं फलं प्रयच्छन्ति। दुर्गाचार्येण निरुक्तभाष्ये स्वकीयायां विवृत्तौ दुर्गविवृत्तौ यज्ञ इति संबंधे उक्तम् आसु संगच्छन्त्यत्र देवताः हविर्गृहीतुं दक्षिणार्थं वा सदस्याः इति। यत्र देवताः हविर्गृहीतुं शीघ्रम् आगच्छन्ति तद्यज्ञः। यत्र सदस्याः इत्युक्ते ऋत्विजः दक्षिणां गृहीतुं शीघ्रम् आगच्छन्ति तद्यज्ञः। तस्य आचरणेन अस्माकं इष्टप्राप्तिः भवति, अनिष्टस्य परिहारः भवति। सोऽयम् उपायः अलौकिकः अत्र न भवति। तस्य उपायस्य बोधकः तस्य उपायस्य च कर्ता स परमात्मा अस्ति, स एव करोति। अतएव वयं तां देवताम् एव प्रार्थयामः। ते देवाः अस्माकं प्रार्थनां स्वीकृत्य अस्माकं कृते अभीष्टं फलं प्रयच्छन्ति। तेन अस्माकं कल्याणं कार्यसिद्धिः भवति। इष्टप्राप्त्यनिष्टपरिहारयोरलौकिकमुपायं यो ग्रन्थो वेदयति। वेदयति इत्युक्ते बोधयति, ज्ञापयति विज्ञाने। स वेदः तस्य ग्रन्थस्य नाम वेद इति। वेद इति कथनेन ज्ञानम् इत्यस्य बोधः भवति इति पूर्वमेव उक्तम्। इदानीं स वेदः नारायण रूपः अस्ति इति श्रुतिस्मृतौ प्रतिपादितम्। वेदो नारायणः साक्षात् स्वयंभूरिति शुश्रुमा इत्युक्तम्। वेदः शिवः शिवो वेदः इति पुराणेषु उक्तम्। एभिः कथनोपकथनैः इदं ज्ञायते यद्वेदः साक्षात् परमात्मा रूपः अस्ति। तत्र स्वरूप भेदात् वेदाः त्रिविधा, संहिता भेदाच्च वेदाः चत्वारः सन्ति। स्वरूप भेदात् ये त्रयः वेदाः सन्ति तेषां नामानि ऋग्यजुः साम अस्ति। ते वेदाः विद्या नाम्ना ज्ञायन्ते। ये च वेदाः संहितारूपाः सन्ति। ते चत्वारः ऋक् संहिता, यजुर्वेद संहिता, सामवेद संहिता, अथर्ववेद संहिता इति चतस्रः संहिताः सन्ति। अत्र स्वरूप भेदेन यः त्रयः वेदः उक्तः तस्मिन् विषये ऋग्भ्यो जातां सर्वसो मूर्तिमाहुः अन्या गतिर्याजुषीहैव शश्वत् सर्वं तेजः सामरूपं हशश्वत् सर्वं हेदं ब्रह्मणा हैव सृष्टम्। इदं सम्पूर्णं जगत् ब्रह्मणा सृष्टम्। तस्य ब्रह्मणः तिस्रः शक्तयः सन्ति। ताः शक्तयः ऋग्भ्यो जातां सर्वसो मूर्तिमाहुः। सर्वासां मूर्तीनां समुत्पादनं ऋग्वेदेन परमात्मना कृतम् इति बुध्यते। सर्वा गतिः याजुषी हैव शश्वत्। गतिः गति इति कथनेन गमनागमन व्यवहारः बुध्यते। आवागमन व्यवहारः आगमनं च प्रतिगमनं च सा गतिः। गतिः याजुषी सर्वा गतिर्याजुषी हैव शश्वत्। सर्वा अपि गतयः यजुर्वेदेन लभ्यन्ते। अतएव सर्वा गतिर्याजुषी हैव शश्वत् इत्युक्तम्। सर्वं तेजः सामरूपम्।
तेजः प्रकाशः इति प्रकाशश्च सामरूपं वर्तते। तेन मूर्तिरूपेण गतिरूपेण तेजरूपेण ब्रह्मा इदं जगत् सृजति। अतएव उक्तं सर्वं हेदं ब्रह्मणा हैव सृष्टं। यजुर्वेदस्य 37तमे अध्याये उक्तमस्ति ऋचं वाचं प्रपद्ये मनो जजुः साम प्राणं प्रपद्ये। अत्र ऋचं वाचं प्रपद्ये इति कथनेन ऋग्वेदेन वाक् इति तत्त्वस्य उत्पत्तिः जाता इत्येव बुध्यते। मनो जजुः प्रपद्ये यजुर्वेदेन मनस्तत्त्वस्य उत्पत्तिर्जाता इति बुध्यते। साम प्राणं प्रपद्ये सामवेदेन प्राणतत्त्वस्योत्पत्तिर्जाता इति बुध्यते। तेन मन प्राण वाक् एतासां तिसृणां शक्तीनां उत्पादिका एषा विद्या त्रयी। सैषा त्रय्येव विद्या तपति। अतएव यजुर्विद्या सामविद्या ऋग्विद्या एताः तिस्रो विद्याः उक्ताः। तिस्रो विद्याः रूपाः स्वरूपभेदात् त्रविधा वेदाः प्रोक्ताः। संहिताभेदाच्च चत्वारो वेदाः सन्ति इत्यपि पूर्वम् उक्तम्। ते सर्वेपि वेदाः द्विविधाः सन्ति। तदुक्तं मैत्रायण्यां द्वे ब्रह्मणि वेदितव्ये शब्द ब्रह्म परं च यत् शब्द ब्रह्मणि निष्णातः परब्रह्माधिगच्छति। द्वे ब्रह्मणि वेदितव्ये ब्रह्मणः स्वरूपद्वयम् अत्र उक्तं। शब्द ब्रह्म रूपम् एकं स्वरूपं परब्रह्म रूपं द्वितीयं। शब्द ब्रह्मणि यो निष्णातो भवति यह पुरुषः शब्द ब्रह्मणि निष्णातताम् अवाप्नोति स परमं पुरुषम् आप्नोति। शब्द ब्रह्मणि निष्णातः परब्रह्माधिगच्छति। स परब्रह्माणम् अधिगन्तुं समर्थो भवति यः शब्द ब्रह्मणि निष्णातः। शब्द ब्रह्म इति कथनेन किं बुध्यते? बागे वेदं सर्वम् इति ऐतरेय आरण्यके उक्तं। सर्वम् इदं वाक् एव। वाक् इति कथनेन यस्य स्पष्टीकरणं भवति, यत् प्रस्फुटं भवति, यत् प्रत्यक्ष गोचरं भवति तत् वाक् तत्त्वम्। ऋचं वाचं प्रपद्ये इति कथनेन ऋग्वेदस्य वाग्रूपत्वं प्रतिपादितं। तेन ऋग्वेदस्य वाग्रूपत्वे प्रतिपादने सति वाग्रूपस्य अस्य समस्तस्यापि चराचरस्य जगतः बोधो भवति। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं भर्तृहरिणा उक्तं वाक्पदीये। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं। शब्द एव पूर्वम् आसीत्। शब्दात् एव इदं सर्वं जगत् उत्पन्नम्। अतएव अत्रेदम् उच्यते यत् शब्द ब्रह्मणि निष्णातः। शब्द ब्रह्मणि यो निष्णातताम् अवाप्नोति स परब्रह्माणम् अधिगन्तुं समर्थो भवति। शब्द ब्रह्म रूपाः इमे वेदाः ऋग् यजुः सामाथर्व वेदाः तेषाम् अध्ययनं कृत्वा परब्रह्माणम् अधिगन्तुं शक्नोति इत्येव बुध्यते। इदानीं पुनः उच्यते यद्वेदाध्ययनेन को लाभः? विषयेऽस्मिन् भगवता मनुना प्रोक्तं वेदशास्त्रार्थ तत्त्वज्ञ यत्र कुत्राश्रमे वसन् यहैव लोके तिष्ठन् ब्रह्म भूयाय कल्प्यते। वेदशास्त्रस्य तत्त्वज्ञानं यस्य पार्श्वे अस्ति स यस्मिन् कस्मिन्नपि आश्रमे वसति अस्मिन् लोके तिष्ठन्नपि स ब्रह्म भूय इव कल्प्यते। सः ब्रह्मरूपः जातः इत्येव उच्यते।
अतएव वेदानाम अध्ययनम इह अनिवार्यत्वेन उक्तम। वेदम अपहाय यत अन्यत्र श्रमं करोति, वेदाध्ययनं त्यक्त्वा यत अन्यत्र श्रमं करोति स एव हीनः उक्तः। अतो वेदानाम अध्ययनं सर्वप्रथमं कर्तव्यमेव, तेनैव ज्ञानावाप्तिः। शब्द ब्रह्मणि निष्णातः परब्रह्माधिगच्छति, वेदाध्ययनेनैव परब्रह्म प्राप्तिः भविष्यति। अस्मिन् लोके ये जीवाः आगताः तेषां गतिः परमात्मनि एव वर्तते। यदि स परमात्मानम् अधिगन्तुं न शक्नोति तर्हि तस्य गतिः न भवति इति स्पष्टम्। मोक्षावाप्तये वेदानाम् अध्ययनम् आवश्यकम्। स्वर्ग प्राप्तये यज्ञानुष्ठानं यथा आवश्यकं यज्ञानुष्ठानाय च वेदाध्ययनम् आवश्यकं तथैव। वेदाध्ययनं विना यज्ञानुष्ठानं न संभवति, यज्ञानुष्ठानं विना स्वर्गलाभः न भवितुमर्हति। अतः वेदाध्ययनं कर्तव्यमेव। इदानीं वेदेषु ऋग्वेदस्य प्रामुख्यं वर्तते। ऋग्वेदे 10 मण्डलानि सन्ति। 10स्वपि मण्डलेषु 28 सूक्तानि सन्ति। 10मे मण्डले 91 सूक्तानि सन्ति। तत्र 29 सूक्तम् इदं नासदीयं सूक्तम्। नासदीय सूक्ते यथा पूर्वम् उक्तं सप्तऋचः सन्ति। नासदासीन्नो सदासीत् तदानीं नासीद्रजो नो व्योमा परो यत् किमा बरीवः कुहकस्य शर्मन् अम्भः किमासीत् गहनं गभीरम्। देवाः साध्याः चिन्तयन्ति तदानीं प्रलयावस्थायां न असत् आसीत् न सत् आसीत्, न रजः आसीत् न व्योमः आसीत्, व्योमात् परः अपि किमपि नासीत्, न व्योमा परो यत्। किमा बरीवः अस्य संसारस्य विश्वस्य आवरणं किम् आसीत् इत्यपि न कोऽपि वक्तुं शक्नोति, न कोऽपि जानाति। कुहकस्य शर्मन्, कः वक्तुं शक्नोति। अम्भः किम् आसीत् गहनं गभीरं, कियत् गभीरं कियत् गहनम् इदं सलिलम् आसीत् इत्यपि न कोऽपि जानाति स्म इति प्रथमे मन्त्रे उक्तम्। द्वितीये मन्त्रे न मृत्युरासीदमृतं न तर्हि न रात्र्या अन्न आसीत् प्रकेतः आनीदवातं स्वधया ततेकं तस्मात् धान्यं न परः किंचनास। न मृत्युरासीत् अमृतं न तर्हि तदानीं प्रलयावस्थायां न मृत्युः आसीत् न च अमृतम् आसीत्। न कस्यापि जन्म भवति स्म न च कस्यापि मृत्युः। न रात्र्या अन्न आसीत् प्रकेतः, न रात्रिः आसीत् न च दिनम् आसीत्। सूर्यात् चन्द्रमसोरभावात्, यतो हि चन्द्रमा आदयो देवाः तदानीं न सन्। ते सृष्ट्युत्पत्ति अनन्तरम् उत्पन्नाः, अतएव तेषाम् अभावात् दिनरात्रिरपि नासीत्। आनीद अपातं स्वधया तदेकं तदानीम् एकम् अवातं, वातरहितम् अवातं प्राण तत्वं यत्र वायोः प्रवेशः नास्ति परन्तु वायुरूपः अस्ति। वायुरूपेण अस्माकं शरीरे प्रविशति, वायुरूपेण एव अस्मात् शरीरात् बहिर्निर्गच्छति। यदा अस्मिन् शरीरे स प्रविशति तदानीं जीवस्य जन्म भवति। यदा अस्मात् शरीरात् बहिरागच्छति तदा अयं जीवः मृत्युमाप्नोति, मृतः स घोषितो भवति। आनीदवातं स्वधया तदेकं तस्मात् धान्यं न परः किंचनास।
तस्मात् अन्यत् ह न किंचन आस, तस्मात् अन्यत् ततो भिन्नः न कश्चित् किमपि आसीत्। तम आसीत् तमसा गूढ़मग्रे अस्मिन् जगति किमपि नासीत्, तम एव आसीत्। तमस रूपेण अभिव्याप्तम आसीत् इदं जगत्। तम एव असत् उच्यते। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्माम अमृतम गमय इत्यस्य व्याख्यायां विद्वांसो वदन्ति तमसो मा ज्योतिर्गमय तमसः सकाशात् ज्योतिः प्रतिनयत, मृत्योः सकाशात् अमृतम गमय मृत्योर्मामृतम गमय, अमृतम प्रापय अमरतां प्रयच्छ मृत्युं विहाय अमरतां प्रयच्छ इति। अत्र तमस एव मृत्युः, प्रकाश एव ज्योतिः एव अमरत्वम्। यदा वयं जन्म गृह्णाम जीवामः अस्मिन् जगति तावत् प्रकाशः भवति, तावत् अस्माकं चक्षुः पश्यति किमपि। चक्षुः यदा पश्यति चक्षुषी प्रकाशः भवति, तेन प्रकाशेन अस्माकं चक्षुः किमपि अवलोकनं कर्तुं समर्थो भवति। अतः प्रकाशः अस्ति चेत् वयं जीवामः, प्रकाशः नास्ति वयं मृताः। तो अमृतम एव ज्योतिः, तमः एव मृत्युः। असतो मा सद्गमय इत्यनेन युज्यते चेत् तमः अंधकारः, मृत्युः उभयोः साधर्म्यं भवति असत् इत्यनेन। असतः सद्गमय तमसो ज्योतिर्गमय मृत्योः अमृतं गमय। प्रथम पंक्तौ आगतानां सर्वेषां शब्दानां एकत्र स्थापनं, द्वितीय पंक्तौ आगतानां सर्वेषां शब्दानां एकत्र स्थापनं क्रियते चेत् उभयोः पंक्त्योः ये शब्दाः प्रतिष्ठिताः सन्ति, समुपस्थापिताः सन्ति, तेषां सम्यगर्थबोधो भवितुमर्हति। तो तम आसीत् तमसा गूढ़मग्रे, तदानीं प्रलयावस्थायाम् अस्मिन् जगति तमः एव आसीत्। तमसा इदं जगत् गूढ़म् आसीत्। गूढ़म् इत्युक्ते व्याप्तम् आसीत्। प्रकेतं सलिलं सर्वमाइदम्, इदं सर्वं जगत् प्रकेते सलिलम् अभिव्याप्तम् आसीत्। सर्वस्मिन् जगति सर्वत्र जलमेव आसीत्, जलमग्नम् इदं जगत् आसीत् इति वक्तुं शक्यते। तुच्छ्येनाभ्वपिहितं यदासीत् तपसस्तन्महिना जायतैकम्। तुच्छ्येन आभु अपिहितम् आसीत्। आभु इति कथनेन बुध्यते आसमन्तात् भूयते इति आभुः। आभूनां परमात्मनः अस्ति। तस्य आभु इत्यस्य परमात्मनः इयं विसृष्टिः, विकार रूपेयं सृष्टिः अभ्व इति उच्यते। आभुना भूयते इति अभ्वः। आभुः परमात्मा, तस्य विकारः अभ्वः। नाम रूपे महती अभ्वे इति उक्तम सत्पथ ब्राह्मणे। तस्य परमात्मनः महती अभ्वे स्तः। के स्तः महती अभ्वे? नाम रूपे। नाम च रूपम च उभे महती अभ्वे स्तः। नाम च रूपम च यस्य अस्ति तत् एव सत्यम, नाम रूपे सत्यम इत्यप्युक्तम्। तेन तुच्छ्येन आभु अपिहितं यदासीत्
तुच्छेन आभुना यद इदम अपिहितम आसीत, अपिहितम इति कथनेन आच्छादितम इति अर्थो बुध्यते। यद्यपि लोके पिहितम भवति, वेदे अपिहितम इति प्रयोगः अत्र व्याकरण शास्त्रस्य भागुड़ीः इति आचार्यः आसीत्, तस्य मतम् अत्र प्रयुक्तं वर्तते, लोके प्रयुज्यते तस्य मतम्। अत्र भागुड़ी मतं न प्रयुक्तम् अस्ति, यतोहि वेदे वेदानन्तरम् एव सर्वे आचार्याः जाताः, अतएव अत्र तेषां मतं न प्रयुज्यते। अपिहितम् इति पदं वर्तते। भागुड़ी mateन वष्टि भागुड़िरल्लोपमवाप्योरुपसर्गयोः आपं चैव हलन्तानां यथा वाचा निशादिशा इति उक्तम्। भागुड़िः वष्टि कथयति, किं कथयति? अत् लोपः, अल्लोपः इति। अत् इत्यस्य लोपः, अकारस्य लोपः कुत्र? अब अप्योः उपसर्गयोः। अत्र अपिहितम्, अस्मिन् शब्दे अपि उपसर्गः। अपि उपसर्गे लोके अकारस्य लोपः भवति भागुड़ी मतेन। वष्टि भागुड़िरल्लोपम् अवाप्योः उपसर्गयोः। परन्तु वेदे तथा न भवति, अतएव अपिहितम्, अपिहितम् इत्युक्तेन आच्छादितम् इत्यर्थबोधो भवति। तपसस्तन्महिना जायत एकम, तस्य परमात्मनः तपसा माहात्म्येन उद्गूर्णेन तपसा इदं जगत् जाते इति मंत्रस्य अर्थः। चतुर्थः मंत्रः अस्ति कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं जदासीत् सतो बन्धुमसति निर्विन्दन् हृदि प्रतिस्या कवयो मनीषा तत् अग्रे कामः समवर्तत। सर्वप्रथमं तस्य परमात्मनो मनसि कामः समुत्पन्नः। एकोहम बहुश्याम प्रजायेय इति अभिलाषा जागृता। तया अभिलाषया सो तपस्तप्तः तपसा तेन इदं जगत् सृष्टम्। तपसा तस्मात् शरीरात् यद् विराट नामको पुरुषः समुत्पन्नः स एव विराट हिरण्यगर्भ रूपेण क्वचित् वर्णितः हिरण्यगर्भ सूक्ते। सोऽयं विराट तस्मिन् विषये पुरुष सूक्ते उच्यते ततो विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत्। स जातः अत्यरिच्यत्। सर्वम इदं जगत अतिरिच्य ततः तस्मात् यज्ञात् विराट अजायत। विराट पुरुषः उत्पन्नोऽभवत्। ततो विराट जायत विराजो अधिपूरुषः। स च विराट पुरुषः उत्पद्य तस्य पुरुषस्य उपरि विराजमानो भूत्। स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः। स जातः अत्यरिच्यत स प्रथमम् उत्पन्नः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेकासीत् इति श्रुतिबलेन। प्रथमम् उत्पद्य स सर्वतः उपरि गत्वा विराजमानो भवत्। तस्मात् अनन्तरं पश्चात् भूमिम् अथो पुरः। अनन्तरं सः भूमेः निर्माणं कृतवान्। पुरः शरीरं
निर्मितवान् इति उच्यते। कामस्तदग्रे समवर्तताधि यदा कामः जागृतः तस्य परमात्मनः मनसि उत्पन्नो भूत्, मनसि एव कामः जायते, तदुच्यते अग्रे। कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यत् आसीत्, यत् कामः मनसः रेतः प्रथमम् आसीत्, प्रथमं रेतः, रेतः इति वीर्य, प्रथमः शक्तिरूपः आसीत्। भगवता मनुना सृष्टि विषये प्रोक्तम्, ततः स्वयं भूर्भगवान् अव्यक्तः व्यञ्जयन्निदं महाभूतादि वृत्तौजाः प्रादुरासीत् तमोनुदः। ततः स्वयं भूः भगवान् अव्यक्तः व्यञ्जयन् इदं जगत्, अव्यक्तम इदं जगत् आसीत् तस्य परमात्मनः मनसि, तस्य जगतः प्रकाशनं कृतवान् स परमात्मा। महाभूतादीनां निर्माणं कृतं तेन, महाभूतानि सन्ति। तदुच्यते तस् मनसः यः प्रथमं रेतः आसीत् स एव तस्य कामरूपः आसीत्। कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यदासीत्, सतो बन्धुमसति निरविन्दन्, तथा सतः स बन्धुः निर्विन्दन् असति, स एव बन्धुः। हृदि प्रतिस्या कवयो मनीषा मनश्चक्षुषा तत् दृष्टवन्तः। इदानीम् उच्यते तिरश्चीनो विततो रश्मिरेषाम् अधस्विदासीत् द्विपरिस्विदासीत्, रेतो धाः आसन् महिमान आसन्, स्वधा अवस्थात् प्रयतिः परस्तात्। तिरश्चीनो विततो रश्मिः येषाम्, येषां रश्मिः तिरश्चीनः विततः। अविद्याकर्मणां चेतन अचेतनवतां प्राणिजातानां निर्माणं यदा स परमात्मा कुर्वन् आसीत् तदानीं रश्मिः येषां सूर्यरश्मि सदृशः कश्चित् रश्मि विशेषः अस्य समस्तस्यापि संसारस्य बन्धकरूपेण आसीत्। अस्मिन् समस्त संसारे तस्य परमात्मनः कश्चित् रश्मि विशेषः व्याप्तो भूत्, तेन इदं जगत् विततः प्रसृतो भूत्। सेयं सृष्टिः अधः स्वित् आसीत् उपरि स्वित् आसीत्, भागद्वयम् अस्याः सृष्टेः आसीत्। केचन लोकाः उपरि वर्तन्ते, केचन लोकाः अधो वर्तन्ते। उपरि ये लोकाः वर्तन्ते ते भूः भुवः स्वः महः जनः तपः सत्यम् इत्यादयो सप्तलोकाः उपरि वर्तन्ते। अधः स्वित् पातालादयः अधो वर्तन्ते। तेन अधः स्विदासीत् उपरि स्वित् आसीत्, भागद्वयेषु अस्य लोकस्य स्थापनम् आसीत्। रेतोधा आसन् महिमान आसन्, तदानीमपि रेतोधाः आसन्। रेतोधाः बीजभूतस्य कर्मणः ये विधातारः सन्ति ते रेतोधाः। रेतं दधातीति रेतोधा। महिमान आसन्, तेपि महात्मानः आसन्। स्वकीयेन माहात्म्येन सर्वत्र यशस्यः आसन्। स्वधा अवस्थात् प्रयतिः परस्तात्। तत्र अस्य प्रपञ्चस्य एकं नाम अस्ति भोग प्रपञ्चः। अत्र भोगः क्रियते। उक्तं भगवता श्रीकृष्णेन, हतो वा प्राप्स्यसि स्वर्गं जितो वा भोक्ष्यसे महीम्। श्रीकृष्णः अर्जुनम् उपदिशति, यदि महाभारत युद्धे त्वं मृत्युम् आप्नोति हतो भविष्यति
तर्हि हतो वा प्राप्स्यसि स्वर्गम वीरगतिम प्राप्नोति जितो वा भोक्ष्यसे महीम यदि युद्धम स्वपक्षे करोति विजितो भवति तर्हि अस्याः पृथिव्याः भोगः करिष्यति इति उपदेशः। तेन इयं पृथ्वी भोग्या अस्ति वीरभोग्या वसुन्धरा ये वीराः सन्ति ते एव अस्याः वसुन्धरायाः भोगं कुर्वन्ति। अत्र नाना रत्नानि सन्ति नानाविध द्रव्याणि सन्ति तेषां द्रव्याणां तेषां रत्नानां सर्वासां तासां व्यवस्थानां भोगः स एव करोति य वीरः। स्वधा अवस्थात् प्रयतिः परस्तात् पृथिव्याः सकाशात् निकृष्टः किमपि तत्त्वम् आसीत् अस्य यः भोक्ता आसीत् स परस्तात् उत्कृष्टः अपि आसीत् निकृष्टोऽपि आसीत् प्रकृष्टोऽपि आसीत् अवस्थात् परस्तात् इति उक्तम्। इदानीम् उच्यते षष्ठ मंत्रः को अद्धा वेद क इह प्रवोचत् कुत आजाता कुत इयं विसृष्टिः अर्वागदेवा अस्य विसर्जनेन अथा को वेद यत आबभूव इति षष्ठः मंत्रः। को अद्धा वेद कः जानाति इयं विसृष्टिः कुत आजाता कुत इति शब्दस्य द्विवारं प्रयोगः। तेन कुतः कुतः कस्मात् कस्मात् स्थानात् इयं विसृष्टि आगता समुत्पन्ना भूत् निमित्त कारणात् उपादान कारणात् च इयं विसृष्टिः समुत्पन्ना भवत् इत्यस्मिन् विषये चिन्त्यते। कुत आजाता कुत इयं विसृष्टिः तर्हि उच्यते अर्वागदेवा अस्य विसर्जनेन अस्य अस्मिन् विषये अस्मिन् सन्दर्भे अर्वागदेवाः इन्द्रादयो देवाः ये सन्ति प्राक्तनाः देवाः ते किमपि जानन्ति ते किमपि वक्तुं शक्नुवन्ति। अर्वागदेवा अस्य विसर्जनेन अथा को वेद यत् आबभूव ते किमपि वक्ष्यन्ति इति वयं चिन्तयामः परन्तु तेऽपि न जानन्ति। अस्याः सृष्टेः प्रलयावस्थायां किं का स्थितिः आसीत् इत्यस्मिन् विषये तेऽपि इन्द्रादयो देवा अपि ये प्राक्तनाः देवाः सन्ति तेऽपि न किमपि जानन्ति। तर्हि अथ को वेद यत् आबभूव कः ज्ञातुं शक्नोति कः वक्तुमर्हति यत् इयं सृष्टिः कुतः जाता कुतः आगता कुतः उत्पन्ना कस्मात् निमित्त कारणात् आगता कस्माच्च उपादान कारणात् आगता इति कः वक्तुं शक्नोति इति प्रश्नः भवति। इयं विसृष्टिर्यत् आबभूव यदि वा दधे यदि वा नो यो अस्याध्यक्षः परमे व्योमन् सो अंगवेद यदि वा न वेद। इयं विसृष्टिः यत् आबभूव यस्मात् स्थानात् यस्मात् निमित्त कारणात् यस्माच्च उपादान कारणात् इयं विसृष्टिः संभूता। इयं विसृष्टिर्यत् आबभूव यदि वा दधे यदि वा नो स परमात्मा इमां सृष्टिं धारयति न वा धारयति इत्यस्मिन् विषये अपि चिन्त्यते। तदानीम् उच्यते यो अस्याध्यक्षः परमे व्योमन् सो अंगवेद यदि वा न वेद। यः अस्य अध्यक्षः वर्तते अस्य समस्त भूत प्रपंचस्य समस्त भोग्य जगतः अध्यक्षोऽस्ति यो अस्याध्यक्षः परमे व्योमन् स परमे व्योम्नि निवसति। सो अंगवेद यदि वा न वेद स एव इमं समस्तं जगत् अस्य विषये जानाति सम्यक्तया जानाति स एव। यदि सोऽपि न जानाति
तर्हि न कोऽपि जानाति यत् इयं विसृष्टिः किम आसीत् कुतः आगता कुतः समुद्भूता इति न कोऽपि ज्ञातुमर्हति यदि सः अस्याध्यक्षः परमात्मा यः परमे व्योमनि तिष्ठति सः यदि न जानाति तर्हि न कोऽपि ज्ञातुमर्हति इति उक्त्वा अस्य सूक्तस्य ये प्रश्नाः आसन् तेषां समाधानं कृतम् अनेन मन्त्रेण सप्तमेन मन्त्रेण। इदानीं विषयसङ्ग्रहः क्रियते। अस्मिन् पाठे नासदीयसूक्तम् इति अधिकृत्य पाठः कृतः। नासदीयसूक्तं ऋग्वेदस्य दशममण्डलस्य 39 सूक्तम् अस्ति। अत्र सप्तऋचः सन्ति। अस्मिन् सूक्ते 10 वादाः प्रयुक्ताः सन्ति। तेषां विषये चर्चा अस्ति। आद्वयोः द्वयोः प्रश्नाः सन्ति। 5 मन्त्रेषु उत्तराणि सन्ति तेषामेव प्रश्नानाम्। अन्तिमं मन्त्रं तस्य परमात्मानं बोधयति, तत्परमात्मानं बोधयति। इदं समस्तं जगत् तेन परमात्मना निर्मितं, स एव अस्मिन् विषये किमपि जानाति, नान्यः कश्चित् जानाति इति अस्मिन् सूक्ते अस्माभिः पठितम्। आशासे अस्य सूक्तस्य अध्ययनेन भवन्तः सर्वेपि प्रलयावस्थायां कीदृशी स्थितिरासीत् अस्याः सृष्टेः इति विषये ज्ञास्यन्ति। जयतु संस्कृतं, जयतु भारतं, जयन्तु वेदाः।